पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। उत्तमम्। निष्प्रपञ्च निर्विकल्प निर्मलं निरामयं चिदेकरूपसन्ततं भजेह राममद्वयं भवाब्धिपोतरूपकं ह्यशे देहकल्पितं गुणाकरं कृपाकरं भजेह राममद्वयं कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् वार्यमाणः सुबहुशो मारीचेन स रावणः न विरधो बालवता शमो रावणतेन ते अनादृत्य तु तद्वाक्यं रावणः कालचोदितः जगाम सह मारीच तस्याश्रमपदं तदा तेन मायाविना दूरम् अपवाह्य नृपात्मजौ जहार भार्यां रामस्य रुद्रं हत्वा जटायुषं रुद्रं च निगतं दृष्ट्वा कृतां श्रुत्वा च मैथिलीं राघवः शोकसन्तप्तो विललापालकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रां दग्ध्वा जटायुषं मार्गमाणो वने सीतां राक्षसं सन्ददर्शः कबन्धं नाम रूपेण विकृतं घोरदर्शनं तं निहत्य महाबाहुः ददाह स्वर्गतश्च सः तवा स चास्य कथामास शबरीं धर्मचारिणीं श्रमणां धर्मनिपुणाम् अभिगच्छेति राघवम् सौम्य गच्छ महातेजाः शबरीं शूद्रसूदनः शबर्या पूजितः सम्यग् रामो दशरथात्मजः पम्पातीरे हनुमता संगतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं शंसद्रामो महाबलः आदित्यस्य दत्तावृत्तं सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकार सख्यं रामेण पीतश्चैवाग्निसाक्षिकम्। श्री गुरुभ्यो नमः। सर्वं कृष्णार्पणमस्तु। धन्यवादः महोदय। महान् सन्तोषः। अस्तु, वयं कालिदासस्य रघुवंशकाव्यं पठन्तः स्मः। वयं द्वितीयसर्गे स्मः। यावत्पर्यन्तं वयं किं दृष्टवन्तः इत्युक्ते, दिलीपः पत्न्या सह सुदक्षिणया सह वसिष्ठस्य धेनोः नन्दिन्याः सेवां करोति स्म। अत्र ईदृश सेवा प्रतिदिनं नन्दिनीं
वनं प्रति चरणार्थं नयनम् अनन्तरं तस्याः सेवा रात्रिसमयेपि तस्याः कृते भोजनदानं तृणदानम् अनन्तरं जलदानं सर्वं यत् आवश्यकं नन्दिन्याः तत्सर्वं सः कुर्वन् आसीत् तस्मिन् विषये सः तत्परः आसीत् महाराजः दिलीपः ईदृशं 21 दिनानि गतानि इतः परं 22तमे दिने किं जातम् इति कविः कालिदासः अत्र वर्णयति दिलीपः रघोः पिता अतः एव रघुवंशः सूर्यवंशः रघुवंशः अस्तु इदानीम् अहं श्लोकं पठामि अन्येद्युरात्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गंगा प्रपातान्तविरूढशष्पं गौरी गुरो गह्वरमाविवेश पुनः पठामि अन्येद्युरात्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गंगा प्रपातान्तविरूढशष्पं गौरी गुरो गह्वरमाविवेश प्रथमं पदविभागं कुर्मः अन्येद्युः आत्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गंगा प्रपातान्तविरूढचष्पं गौरी गुरोः गह्वरम् आविवेश गंगा प्रपातान्तविरूढचष्पम् एकपदं समस्तपदम् अनन्तरम् अत्र सन्धि विषये पश्यामः अन्येद्युः अत्र विसर्गसन्धिः अस्ति विसर्गस्य स्थाने रेपादेशः अनन्तरम् आत्मानुचरस्य समस्तपदं तथापि समस्तपदे अपि सन्धिकार्यं भवति इति कारणात् अत्र एक सन्धिः अस्ति आत्म अनुचरस्य अत्र सवर्णदीर्घसन्धिः अस्ति आत्मानुचरस्य भावं तत्र अनुस्वारसन्धिः अस्ति अनन्तरं मुनिहोमधेनुः तदपि एकसमस्तपदं गंगा प्रपातान्तविरूढचष्पम् अत्र प्रपातान्त सवर्णदीर्घसन्धिः समस्तपदम् एव अनन्तरं षष्पं तत्र अनुस्वारसन्धिः अस्ति गौरी गुरोः गह्वरम् अत्र विसर्गसन्धिः विसर्गस्य स्थाने रेपादेशः गह्वरम् आविवेश अत्र सन्धिः नास्ति किमर्थमहं सन्धि विषये वदन् अस्मि इत्युक्ते यदा वयं श्लोकं पठामः तदा पदविभागः करणीयः एव तदनन्तरमेव अर्थं स्फुरति भावार्थं पश्यामः अनन्तरं पदार्थं पश्यामः सर्वं कथं साध्यं भवति इत्युक्ते सन्धिविच्छेदात् परमेव अतः पदविभागात् परमेव भवितुमर्हति अतः सन्धिज्ञानम् आवश्यकम् अतः वयं सर्वदा तस्मिन् विषये अपडेट् कुर्वन्तः भवामः अस्तु इदानीम् अर्थं पश्यामः अन्येद्युः इत्युक्ते अन्य दिने इति अर्थे भवति किन्तु अत्र
कः विषयः इत्युक्ते पूर्वं सः उक्तवान् 21 दिनानि गतानि इति। अनन्तरम् अन्येद्युः इत्युक्ते 22तमे दिने इति अर्थे भवति। यद्यपि अन्ये दिने इत्युक्ते अनदर् डे इति भवितुमर्हति, अत्र 22तमे दिने इति अर्थः सन्दर्भवशात् अन्येद्युः अन्य 22तमे दिने आत्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गौरी गुरोः गह्वरम् आविवेश। मुनिहोमधेनुः नन्दिनी, वशिष्ठस्य होमधेनुः नन्दिनी आविवेश प्रविष्टवती। कुत्र प्रविष्टवती इत्युक्ते गह्वरं प्रविष्टवती। गह्वरम् इत्युक्ते गुहाम्, एकां गुहां सा 22तमे दिने नन्दिनी प्रविष्टवती। आविवेश लिट् विश् धातु, आविवेश प्रविष्टवती। का प्रविष्टवती इति मुनि होमधेनुः नन्दिनी प्रविष्टवती। सा कुत्र प्रविष्टवती अथवा किं प्रविष्टवती? गह्वरं प्रविष्टवती। गह्वरम् इत्युक्ते गुहां प्रविष्टवती। कस्य गुहां? गौरी गुरोः गुहां। गौरी इत्युक्ते पार्वती, गुरुः इत्युक्ते बहु अर्थाः भवन्ति। अत्र ज्येष्ठाः इति अर्थे भवति, पिता इति अर्थे अपि भवति गुरुः। गौर्याः गुरुः हिमवान्, पार्वत्याः गुरुः। अतः हिमालयपर्वतः तस्य गौर्याः पितुः प्रदेशः। अतः हिमालये विद्यमानां गुहां सा प्रविष्टवती नन्दिनी। पुनः नन्दिनी अत्र गुहा विषये पुनः वदति, तद् अनन्तरं पश्यामः। गंगा प्रभात विरूढषष्ठं तद् पश्यामः। अनन्तरं किमर्थम् ईदृशं सा कृतवती? गह्वरं प्रविष्टवती। गह्वरम् इति गुहां प्रविष्टवती। सा आत्मानुचरस्य भावं जिज्ञासमाना आसीत्। जिज्ञासमाना इत्युक्ते ज्ञातुम् इच्छा। ज्ञा जानाति, ज्ञा धातुः। ज्ञासते सन्, वयं सन् पठितवन्तः। ज्ञा प्लस् सन् ज्ञासते। तद् अत्र यद्यपि जानाति परस्मैपदी, सन् सामान्यतया किं करोति? पूर्व धातुः परस्मैपदी भवति चेत् परस्मैपदी एव भवति, सन् अनन्तरमपि, सन् प्रत्यात् परमपि। आत्मनेपदी आत्मनेपदी एव भवति। किन्तु चतुर्णां विषये एक परिवर्तनं भवति। वयं पठितवन्तः। ज्ञा धातु, श्रु धातु, स्मृ धातु, अनन्तरं दृश्य धातु। चतुर्णां विषये परस्मैपदी यद्यपि परस्मैपदी, अत्र सन् प्रत्यय योजनेन आत्मनेपदी भवति, धातु भवति। अतः अत्र जिज्ञासते, जिज्ञासते आत्मनेपदी इति कारणात् अत्र शानच् जिज्ञासमाना। ज्ञातुम् इच्छन्ति नन्दिनी। किं ज्ञातुम् इच्छन्ति आसीत्? भावं ज्ञातुम् इच्छन्ति आसीत्। कस्य? आत्मानुचरस्य, स्वस्य अनुचरस्य दिलीपस्य। सः प्रतिदिनं स्वस्य अनुचरं करोति किल, सेवां करोति किल, तस्य भावम् इत्युक्ते सेवाभावं, तद् अभिप्रायः अथवा तस्य दृढत्वं, तस्य सेवा मध्ये कीदृश दृढभावं दिलीपस्य अस्ति इति ज्ञातुम् इच्छन्ती नन्दिनी अत्र एकं कार्यं कृतवती। किं कृतवती? सा अत्र हिमालय पर्वते
विद्यमान एकां गुहां सा प्रविष्टवती। सा गुहा कीदृशी आसीत् इत्युक्ते गङ्गाप्रपातान्तविरूढचष्मम्। गङ्गा नदी प्रवहति किल, तत्र एक प्रपातः पतति इति प्रपतति इति प्रपातः, जलपातः इति अर्थः, वाटर्फाल्, गङ्गा नद्याः एक जलपातः। तत्र तस्मिन् समीपे, अन्त इत्युक्ते समीपे अथवा तस्मिन् प्रदेशे विरूढचष्मं, विरूढानि चष्मानि, चष्मम् इत्युक्ते तृणं, तदपि बालतृणं। धेनवः बालतृणानि बहु इच्छन्ति, अतः चष्मम् इत्युक्ते बालतृणं, तद् विरूढानि चष्मानि। विरूढ इत्युक्ते रुह् धातु, अत्र ग्रोन् अप् इति अर्थे। जातानि बालतृणानि समीपे आसन्, चष्मानि आसन्। अत्र कः अर्थः? गंगा प्रपात जलपात वाटरफॉल समीपे एका गुहा आसीत्। तत्र गुहायां विरूढचष्मानि आसन्। तादृशीं गुहाम् अथवा तादृशं गह्वरं, गह्वरं नपुंसकलिङ्ग पदं, गुहा स्त्रीलिङ्ग पदं, नन्दिनी प्रविष्टवती। इदानीम् एक सीन् पश्यतु, दृश्यं किम् इत्युक्ते द्वाविंशतितमे दिने दिलीपः नन्दिनी चरणार्थं वनं प्रति नयति। सा नन्दिनी वने गच्छति। तत्र समीपे गंगा नदी प्रवहति। गंगा नद्याः एक जलपातः भवति, अत्र एक वाटर्फाल्। तस्मिन् प्रदेशे तत्र एक समीपे एका गुहा अस्ति। गुहायां नूतनानि बालतृणानि, जातानि तृणानि सन्ति। तत्र होमधेनुः, ऋषेः होमधेनुः, वसिष्ठस्य धेनुः नन्दिनी प्रविष्टवती। किमर्थं गह्वरं प्रविष्टवती? गह्वरमपि कुत्र अस्ति? गह्वरं हिमालयपर्वते अस्ति। गौरीगुरोः गह्वरं। गौरीगुरुः इत्युक्ते अत्र गौर्याः गुरुः पार्वत्याः पिता, अत्र हिमवान्। अत्र तस्य हिमालयस्य गुहायां सा नन्दिनी प्रविष्टवती। किमर्थं प्रविष्टवती? अत्र तस्य अनुचरस्य दिलीपस्य भावं, भक्तिं, सेवाभक्तिं कीदृशम् अस्ति, कस्य दृढत्वं कियत् अस्ति इति ज्ञातुम् इच्छन्ती नन्दिनी गुहां प्रविष्टवती। अस्तु, इदानीम् अग्रे गच्छामः। अन्वयः पुस्तके अस्ति। अन्येद्युः मुनिः होमधेनुः आत्मानुचरस्य भावं जिज्ञासमाना गंगा प्रपातान्त विरूढचष्मं गौरीगुरोः गह्वरम् आविवेश। कृपया सर्वे पुस्तकं स्वीकुर्वन्तु। पुस्तके पुटसंख्या 69, पाठः चतुर्थपाठः। आङ्ग्लपुस्तकस्य पुटसंख्याम् उक्तवान्। पाठः चतुर्थ, अत्र पञ्चम श्लोकेषु अन्वयक्रमः। अत्र श्लोकः अस्ति। अन्येद्युरात्मानुचरस्य भावं जिज्ञासमाना मुनिः होमधेनुः गंगा प्रपातान्त विरूढचष्मं गौरीगुरो गह्वरमाविवेश। तमिळ् पुस्तकमध्ये 104 पुटसङ्ख्या। पदविभागं वयं दृष्टवन्तः। अनन्तरम् अन्वयमपि पुस्तकेपि अस्ति, अहम् अत्र उट्टङ्कितवान्, तदपि वयं दृष्टवन्तः। प्रतिपदार्थविषये अहम् उक्तवान्। इदानीं तात्पर्यम् अत्र पुस्तके अस्ति, अहं पठामि।
भवन्तः शृण्वन्तु। 21 दिनानि गतानि। 22तमे दिने एका घटना अभवत्। मुनिधेनुः नन्दिनी दिलीपस्य भावं परीक्षितुम् इष्टवती। अतः सा तस्मिन् दिने गङ्गाप्रपाते यत्र तृणानि बहूनि आसन् तादृशम् एकं महागह्वरं गुहां प्रविष्टवती। इदानीम् अन्वयरचनां कुर्मः। अत्र क्रियापदं किम्? आविवेश। सर्वदा यदा वयम् अन्वयरचनां कुर्मः, अन्वयं कर्तुम् इच्छामः, अनन्तरम् आकाङ्क्षापद्धतिम् अनुसरामः, तदा प्रथमं किं करणीयं? क्रियापदं किं कुत्र अस्ति यद् दृष्ट्वा क्रियापदं वयम् आरम्भे तस्य उच्चारणं कुर्मः। आविवेश अर्थः प्रविष्टवती। का आविवेश? मुनिहोमधेनुः आविवेश कर्तृपदम्। कीदृशी मुनिहोमधेनुः? इदानीं कीदृशी इति प्रश्नः किमर्थम् इत्युक्ते अत्र एक विशेष्यं भवति। अत्र मुनिहोमधेनुः विशेष्यं, तस्य विशेषणानि अपि अत्र उक्तानि सन्ति। अत्र विशेषणानां तद् अत्र पदम् आनेतुं वयम् ईदृशं प्रश्नं कुर्मः। कीदृशी मुनिहोमधेनुः? जिज्ञासमाना मुनिहोमधेनुः। ज्ञातुम् इच्छन्ति धेनुः। कं जिज्ञासमाना? भावं जिज्ञासमाना। दिलीपस्य सेवाभक्तिं जिज्ञासमाना अथवा तस्य दृढत्वं दार्ढ्यं जिज्ञासमाना। कस्य भावम्? आत्मानुचरस्य दिलीपस्य। किम् आविवेश? गह्वरम् आविवेश। गह्वरम् इत्युक्ते गुहा। गह्वरम् आविवेश। कीदृशं गह्वरं? गङ्गाप्रपातान्त विरूढचष्पम्। कस्य गह्वरं? गौरीगुरोः। अत्र पार्वत्याः पितुः गह्वरम्। कदा आविवेश? अन्येद्युः। अन्यदिने 22तमे दिने। इदानीं यदा वयम् ईदृशम् अन्वयरचनां कुर्मः चेत् तत्र अन्वयः मिलति। वाक्यरीत्या वयं पदानां रीअरेञ्ज् कर्तुं शक्नुमः। तादृशमेव वयं कृतवन्तः। अस्तु, इदानीं तात्पर्यमपि वयं पठितवन्तः। अन्वयरचना अभवत्। इदानीं पदविश्लेषणं। पदविश्लेषणम् एकैकपदस्य परिचयः एव पदविश्लेषणं। மகதியா இப்போ வந்து கிம் வித்தியாசமானா யாருடைய இது பண்ணும்போது திலீபஸ்திய சேவா, என்னது சேவா, அது எப்படி சொல்றது? அது அந்த வேர்டுக்கு अत्र जिज्ञासमाना कुत्र अन्वेति? नन्दिनीम् अन्वेति। नन्दिनी जिज्ञासमाना आसीत्। जिज्ञासमाना नन्दिन्याः विशेषणं। सा ज्ञातुम् इच्छन्ति। किं ज्ञातुम् इच्छन्ति? भावं ज्ञातुम् इच्छन्ति। कस्य भावं ज्ञातुम् इच्छन्ति? अनुचरस्य, स्वस्य अनुचरस्य। स्वस्य अनुचरः कः? दिलीपः, आत्मानुचरस्य। अत्र कीदृशसन्देहः अस्ति? वदतु। அதுதான், வேற ஒண்ணும் இல்லை. யாருடைய என்பது திலீபஸ்ய சேவா கர்த்தும் இச்சந்தியா? என்ன இல்ல, அவருடைய சேவையை தெரிஞ்சுக்கொள்றதுக்கு. सा परीक्षां कर्तुम् इच्छन्ति। ओ, इदानीं धन्यवादः। दिलीपः सेवां कुर्वन् अस्ति। तस्य सेवाभावम् इत्युक्ते सेवाभक्तिं कीदृशम् अस्ति, तस्य दृढत्वं कियत् इति सा परीक्षां कर्तुम् इष्टवती नन्दिनी।
इदानीं परीक्षासमयः, सः परीक्षां करोति, तस्य सेवा तस्य दृढत्वं, हौ स्ट्राङ्ग् ईस् इन् हिस् सर्विस्, तद् परीक्षां कर्तुं सः इच्छति। इदानीं स्पष्टम्? स्पष्टं महोदय। अस्तु, इदानीं वयम् अत्र पदविश्लेषणं, एकैकपदस्य विषये वयं विश्लेषणं कुर्मः, अथवा विवरणम्। अत्र आरम्भे अन्येद्युः, एक अव्ययम्, अन्येद्युः। अनन्तरम् आत्मानुचरस्य, आत्मानुचरशब्दः, आत्मानुचरशब्दः पुल्लिङ्गः अकारान्तः, षष्ठी विभक्ति एकवचनम्। अनन्तरं भावं, भावशब्दः अकारान्तः पुल्लिङ्गः भावशब्दः, द्वितीया विभक्ति एकवचनम्। जिज्ञासमाना आकारान्तः स्त्रीलिङ्गशब्दः, जिज्ञासमाना प्रथमा विभक्ति एकवचनम्। शानच् पदं, शानच् त्रिषु लिङ्गेषु भवति। अत्र होमधेनुः नन्दिनी स्त्रीलिङ्गे अस्ति इति कारणात् अत्र विशेषणं, होमधेनोः विशेषणम् इति कारणात् तदपि स्त्रीलिङ्गरूपं स्वीकरोति, जिज्ञासमाना इति। अर्थः ज्ञातुम् इच्छन्ति इति अर्थे जिज्ञासमाना। अनन्तरं मुनिहोमधेनुः, धेनुः उकारान्तः स्त्रीलिङ्गः, मुनिहोमधेनु शब्दः प्रथमा विभक्ति एकवचनम्। अनन्तरं गङ्गाप्रपातान्तविरूढचष्पम्, अत्र एतत् पदं कस्य विशेषणम् इत्युक्ते गह्वरस्य विशेषणं। गह्वरं नपुंसकलिङ्गपदम् इति कारणात् एतदपि नपुंसकलिङ्गे भवति। अतः गङ्गाप्रपातान्तविरूढचष्प शब्दस्य शब्दः अकारान्तः नपुंसकलिङ्गः, गङ्गाप्रपातान्तविरूढचष्प शब्दः द्वितीया विभक्ति एकवचनं। कारणं गङ्गाप्रपातान्तविरूढचष्पम् आविवेश, अतः एतत् द्वितीया विभक्ति। नपुंसकलिङ्गे इति कारणात् प्रथमा विभक्ति द्वितीया विभक्ति रूपं समानं भवति। अत्र पदे तस्य स्थानं किम् इति दृष्ट्वा, तस्य कारकं दृष्ट्वा एतद् द्वितीया वा प्रथमा वा इति अस्माभिः द्रष्टव्यम्। कारणं नपुंसकलिङ्गे समानरूपं भवति, पुल्लिङ्गे तु रूपं भिन्नं भवति इति साक्षात् वयं ज्ञातुं शक्नुमः। अत्र किञ्चित् द्रष्टव्यम्। अतः अत्र द्वितीया विभक्ति एकवचनं। स्पष्टम्? अनन्तरं गौरी गुरु शब्दः उकारान्तः पुल्लिङ्गशब्दः, गौरी गुरोः षष्ठी विभक्ति एकवचनम्। गुरुः शब्दः पुल्लिङ्गपदं, गौरी गुरुः, अतः शब्दः गौरी गुरु। अनन्तरं गह्वरम् अकारान्तः नपुंसकलिङ्गः, गह्वरशब्दः, गह्वरम् आविवेश, अतः द्वितीया विभक्ति एकवचनम्। आविवेश आङ् उपसर्गः, विश्व धातुः, लिट् विवेश। यदा डब्लिङ्ग् भवति तदा वयं जानीमः एतद् लिट् इति, विवेश। तदपि प्रथमपुरुष एकवचनम्। अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् पृच्छतु।
पदविषये वा अथवा अत्र भावार्थविषये वा किमपि सन्देहः अस्ति चेत् कृपया पृच्छतु। वयम् इतः परं समासविषये पश्यामः। सन्देहः अस्ति वा? इदानीं विषयः कः? महोदय गह्वरं गह्वरम् इत्युक्ते गुहा, केव्। ओके धन्यवादः। उत्तमम्। மகோதயா किमपि நைன்த் மகோதயா நெக்ஸ்ட் கடைசி இது ஆங்கு அது எப்படி வருது மகோதயா? उपसर्ग आगच्छति इति वदामः किल, तदेव उपसर्गः। गच्छति आगच्छति, नयति आनयति, तदेव आङ् उपसर्गः। अत्र आविवेश इत्युक्ते प्रविष्टवती इति अर्थः भवति। उपसर्गः धातोः पूर्वं भवति, अतः एतद् परिचितमेव। आगच्छति, आनयति, तादृशम्। अन्ये किमपि सन्देहः अस्ति वा? अस्तु, इदानीं वयं अत्र विद्यमान समस्तपदानां विषये पश्यामः। आत्मानुचरस्य, आत्मनः अनुचरः, आत्मानुचरः षष्ठी तत्पुरुषः। आत्मा इति पदं तस्य प्रातिपदिकम् आत्मन्, नकारान्त प्रातिपदिकम्, अतः तद् रूपं गुणिन् शब्दवत् रूपं स्वीकरोति, अतः आत्मनः षष्ठीरूपम्, अतः षष्ठी तत्पुरुषः। अनन्तरं तद् अत्र आत्मानुचरस्य इति षष्ठ्यन्तं पदं तद् सूचयितुं वयं कमा कृत्वा तस्य इति वयं लिखामः। नो चेत् किं भवति, आत्मानुचरः इति एव रूपं मिलति। आत्मनः अनुचरः आत्मानुचरः, किन्तु आत्मानुचरस्य इति अत्र दर्शनीयं। तन्निमित्तमेव वयं किं कुर्मः, आत्मानुचरः इति दर्शयित्वा तद् प्रथमा विभक्ति एकवचने अस्ति, कमा कृत्वा तस्य इति पद्धति, तादृशं वयं कुर्मः, तावदेव। अनन्तरम् अन्य एकपदम् अस्ति मुनि होमधेनुः। अत्र होमस्य धेनुः होमधेनुः षष्ठी तत्पुरुषः, मुनेः होमधेनुः मुनिहोमधेनुः, पुनः षष्ठी तत्पुरुषः। मुनिः इकारान्त पुल्लिङ्गपदं, प्रातिपदिकं मुनि प्रातिपदिकं पुल्लिङ्ग प्रातिपदिकम् इति कारणात् तद् षष्ठीरूपम् एकवचने मुनेः। अस्तु, अनन्तरं गङ्गाप्रपातान्तविरूढचष्पम्। गङ्गायाः प्रपातः, गङ्गाप्रपातः, पातः पतति इति पातः, प्रपातः तदेव अर्थः, जलपातः इति अर्थे भवति। जलं पतति, एक फाल्, वाटर्फाल्, गङ्गानद्यां भवति यत्। गङ्गायाः प्रपातः षष्ठी तत्पुरुषः। अनन्तरं गङ्गा प्रपातस्य अन्तः, अन्तः इत्युक्ते कः अर्थः इत्युक्ते समीपे इति एकः अर्थः भवति, दूरे अपि एकः अर्थः भवति। अत्र सन्दर्भवशात् समीपे इति अर्थः भवति। अतः गङ्गा प्रपातस्य अन्तः पुनः षष्ठी तत्पुरुषः। गङ्गा प्रपातान्तः इति वयं प्राप्तवन्तः। इदानीं पश्यतु, गङ्गा इति एकं प्रातिपदिकं, प्रपात इति एकं प्रातिपदिकं, अन्त इति एकं प्रातिपदिकं, विरूढ इति एकं प्रातिपदिकं, षष्ठ इति प्रातिपदिकं, बहु प्रातिपदिकानि सन्ति। अतः वयं कथं माला इव वयं रचनां कुर्मः सर्वं वयं दृष्टवन्तः अत्र समासपाठे। इदानीं तस्य पुनस्मारणं भवति, तावदेव। अतः गङ्गाप्रपातस्य अन्तः एकैकं योजनीयं मालावत्, गङ्गाप्रपातान्तः। अनन्तरं विरूढचष्पं, विरूढानि चष्पाणि, तद् पर्याप्तमेव। नो चेत् विरूढानि च तानि षष्पाणि च। षष्पम् इत्युक्ते तृणं, बालतृणं, यङ्ग् ग्रास्। विरूढम् इत्युक्ते ग्रोन् अप्, इदानीं किञ्चित् टाल् अभवत्, अथवा जातानि तृणानि इति अर्थे भवति। विरूढानि इति एतद् कर्मधारयः। विरूढानि षष्पाणि, अत्र विरूढ एक विशेषणमिति कारणात् विशेषणपूर्वपद कर्मधारयः।
अनन्तरम् इदानीं योजयामः गङ्गाप्रपातान्ते विरूढचष्पाणि तर्हि सप्तमी तत्पुरुषः गङ्गाप्रपातान्ते गङ्गायाः प्रपातः चलति तत्र समीपे विरूढचष्पाणि विरूढानि चष्पाणि एतद् प्रपातान्ते अत्र कुत्र इति अर्थे भवति तस्मिन् स्थाने इति अर्थे अत्र सप्तमी तत्पुरुषः किन्तु यावत् पर्यन्तम् अस्माभिः गन्तव्यं तावत् दूरं गन्तव्यमेव कारणं गङ्गाप्रपातान्त विरूढचष्पम् एक विशेषणं कस्य विशेषणं गह्वरस्य विशेषणम् अतः गह्वरम् अर्थः गह्वरम् अन्वेति अतः अन्ते एतद् बहुव्रीहि एव यद्यपि मध्ये मध्ये षष्ठी तत्पुरुषः अनन्तरं कर्मधारय अनन्तरं सप्तमी तत्पुरुषः सर्वं भवतु किन्तु लास्ट् स्टेप् एक बहुव्रीहि एव आवश्यकः अतः तत्सर्वं कथम् आनयामः सर्वम् उत्तमरीत्या अत्र कविः लिखितवान् अस्ति अतः वयम् एक अभ्यासः इदानीं समस्त समासं पठामः चेत् एतत् सर्वं पश्यामः चेत् बहु स्पष्टं भवति अस्तु यावत् पर्यन्तं वयम् आगतवन्तः गङ्गाप्रपातान्ते विरूढचष्पाणि सन्ति अस्तु इदानीं कथं कनेक्ट् कुर्मः अत्र गङ्गाप्रपातान्त विरूढचष्पाणि यस्मिन् तत् गह्वरम् इति अर्थे भवति अतः गङ्गाप्रपातान्त विरूढचष्पाणि यस्मिन् तत् तद् गह्वरं प्रति अन्वेति इति कारणात् बहुव्रीहि अतः विग्रहवाक्यं गङ्गाप्रपातान्त विरूढचष्पाणि यस्मिन् तत् तत्र विरूढचष्पाणि सन्ति कुत्र गह्वरे अतः गह्वरस्य एक विशेषणं तादृश गह्वरं सा प्रविष्टवती इत्यर्थे गह्वरस्य विशेषणं चष्पम् इति बालतृणं वयं दृष्टवन्तः अनन्तरम् अन्य एकपदम् अस्ति गौरी गुरोः गौर्याः गुरुः षष्ठी तत्पुरुषः गुरोः तद् षष्ठीरूपं सूचयितुं कमा कृत्वा तस्य इति लिखामः गौरी गुरुः कमा तस्य गौरी गुरोः गुरुः इत्युक्ते बहु ज्येष्ठः गुरुः सर्व भिन्न अर्थाः भवन्ति किन्तु अत्र पिता इत्यर्थे गुरुः इति पिता अपि एकः अर्थः अतः अत्र पिता अर्थः एव अपेक्षित अर्थः अस्तु अनन्तरम् अत्र अलङ्कारः केवलं शब्दालङ्कारः अस्ति अर्थालङ्कारः नास्ति अत्र पश्यामः चेत् अनुप्रासः अस्ति अन्येद्यो आत्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गङ्गाप्रपातान्त विरूढचष्पं गौरी गुरो गह्वरमाविवेश ग ग ग सर्वम् अस्ति भवन्तः द्रष्टुं शक्नुवन्ति अतः यदा श्लोकं वयम् उच्चारयामः तदा एव अनुप्रासः अस्ति इति दृश्यते पात पात अनन्तरं प्रपात पकारः बहुवारं भवति सर्वं भवन्तः द्रष्टुं शक्नुवन्ति एकः अनुप्रासः अस्ति वृत्ति अनुप्रासः व्यञ्जनानां पुनः पुनः अनुवर्तनं भवति अनन्तरं वृत्तं तु इन्द्रवज्रावृत्तं कारणं किम् इत्युक्ते अत्र अन्येद्युः प्रथमपादस्य आरम्भ अक्षरं गुरु अनन्तरं जिज्ञासमाना यद्यपि जी परे संयुक्त अक्षरम् अस्ति इति कारणात् गुरु भवति गंगा यद्यपि ग ह्रस्व किन्तु परे एक संयुक्त अक्षरम् इति कारणात् गुरु संज्ञां प्राप्नोति गौ गुरु संज्ञा एव सर्वपादेषु गुरु संज्ञा अस्ति इति कारणात् एतद् इन्द्रवज्र एतद् उपजातिवृत्तं नास्ति अत्र प्रथमपादः अपि इन्द्रवज्रावृत्ते द्वितीय अपि इन्द्रवज्रावृत्ते तृतीय अपि इन्द्रवज्रावृत्ते चतुर्थी अपि इन्द्रवज्रावृत्ते अस्ति इति कारणात् छन्दः इन्द्रवज्रावृत्तम् अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् कृपया पृच्छतु नो चेत् वयम् अग्रे गच्छामः श्लोकस्य अर्थः ज्ञातः वा
अथवा किमपि पदस्य अथवा प्रयोगस्य विषये किमपि सन्देहः अस्ति वा? अस्तु, अग्रे गच्छामः। अग्रिमः श्लोकः अहम् एकवारं पठामि। ततो मृगेन्द्रस्य मृगेन्द्रगामी वादाय वद्यस्य शरं शरण्यः जाताभिषङ्गो नृपतिर्निषङ्गात् दर्तुमैच्छत् प्रसभोद्धृतारिः। पुनः एकवारं पठामि। ततो मृगेन्द्रस्य मृगेन्द्रगामी वदाय वद्यस्य शरं शरण्यः जाताभिषङ्गो नृपतिर्निषङ्गात् उद्धर्तुमैच्छत् प्रसभोद्धृतारिः। पदविभागः। ततः मृगेन्द्रस्य मृगेन्द्रगामी वदाय वद्यस्य शरं शरण्यः जाताभिषङ्गः नृपतिः निषङ्गात् उद्धर्तुम् ऐच्छत् प्रसभोद्धृत अरिः इति पदविभागः। ततः अनन्तरं मृगेन्द्र, अत्र एक विसर्गसन्धि अस्ति। विसर्ग, ततः विसर्गस्य स्थाने उकारादेशः उत्वम्, अनन्तरम् आ उ ओ, अत्र पुनः एक गुणसन्धि। मृग इन्द्र मृगेन्द्र समस्तपदं, पुनः अत्र एक आयि एक गुणसन्धि अस्ति। अनन्तरं शरं शरण्यः अनुस्वारसन्धिः, जाताभिषङ्गः अत्र विसर्गसन्धि, विसर्गस्य स्थाने उकार आदेशः, अतः पुनः आ उ एक गुणसन्धि वो। अनन्तरं नृपतिर्निषङ्गात्, नृपतिः अत्र पुनः एक विसर्गसन्धि, विसर्गस्य स्थाने रेपादेशः। निषङ्गात् उद्धर्तुम्, अत्र जस्त्वसन्धि, तकारः दकारः जातः, जस्त्वसन्धि अस्ति। उद्धर्तुम् ऐच्छत्। अनन्तरं प्रसभ उद्धृत प्रसभोद्धृत, पुनः अत्र अकार उकार गुणसन्धि। अनन्तरम् उद्धृत अरिः उद्धृतारिः, अत्र सवर्णदीर्घसन्धिः। अत्र जाताभिषङ्ग, तत्रापि एक सवर्णदीर्घसन्धिः अस्ति। जात अभिषङ्ग, अत्र जाताभिषङ्ग सवर्णदीर्घसन्धिः। अनन्तरम् उद्धृत अरिः उद्धृतारिः सवर्णदीर्घसन्धिः। अत्र मृगेन्द्रस्य मृगेन्द्रगामी जाताभिषङ्गः नृपतिः प्रसभोद्धृतारिः, एतत् सर्वम् एतानि पदानि समस्तपदानि। अत्र कः विषयः इत्युक्ते, ततः मृगेन्द्रस्य मृगेन्द्रगामी वदाय वद्यस्य शरं शरण्यः जाताभिषङ्गो नृपतिर्निषङ्गात् उद्धर्तुमैच्छत् प्रसभोद्धृतारिः। पूर्वश्लोकः एतत् 230, पूर्वश्लोकस्य संख्या 226 मध्ये अत्र श्लोकाः सन्ति, ते त्यक्ताः, कारणं चयनं कृत्वा अत्र स्थापितवन्तः। कः विषयः इत्युक्ते, इदानीं नन्दिनी दिलीपस्य सेवाभावं, तस्य सेवायाः भक्तिं, तस्य दृढत्वं ज्ञातुं परीक्षां कर्तुम् इष्टवती। अतः सा एकां गुहां प्रविष्टवती। बहु उत्तमदृश्यम् आसीत्। इदानीं सः किं कृतवान् इत्युक्ते, नन्दिनी तु अत्र सा चरति। अनन्तरं हिमालयपर्वतः बहु सुन्दरः, दृश्यं सुन्दरम् आसीत् इति कारणात् सः तस्य आस्वादनं कुर्वन् आसीत्, इतः ततः पश्यन् आसीत्, यदा वयं पश्यामः किल तादृशं। तत्क्षणे एकः सिंहः नन्दिन्याः आक्रमणं
कृतवान् सिंहः। इदानीं सिंहः नन्दिन्याः उपरि अस्ति। तस्य नन्दिनी क्रन्दनं करोति, उच्चैः क्रन्दनं करोति। आक्रमणं जातं सिंहेन, कारणात् नन्दिनी उच्चैः शब्दं कृतवती। तत् श्रुत्वा तस्य चकितः जातः। सः किं चिन्तितवान् इत्युक्ते एषा तु गुरोः धेनुः, अनन्तरं कामधेनुः पुत्री। अत्र वातावरणं सम्यक् अस्ति, कीदृश असम्भावः भवितुमर्हति इति एकक्षणमात्रेण सः अन्यत्र पश्यन् आसीत्। धेनुः दिलीपस्य गोचरे न आसीत्, एकक्षणमेव। तस्मिन् क्षणे एकः सिंहः आक्रमणं कृतवान्। इदानीं सीन् ततः इति अत्र पूर्वश्लोकात् एक अन्वयः। तदनन्तरम् इदानीं सिंहः नन्दिन्याः उपरि अस्ति, तस्य आक्रमणं कुर्वन् अस्ति। अनन्तरं सः सिंहः किञ्चित् दूरमपि तां धेनुं नीतवान् अपि। एतत् सर्वं पूर्वश्लोकेषु वर्णितः अस्ति। इदानीं तदनन्तरं तद् दृष्ट्वा तदनन्तरं मृगेन्द्रगामी वदाय वद्यस्य शरं शरण्यः जाताभिषङ्गे नृपतिर्निषङ्गात् उद्धर्तुमैच्छत् प्रसभोद्धृतारिः। इदानीं दिलीपः किं करोति? दिलीपः एकक्षणं जाताभिषङ्गः जातः अभिषङ्गः। अभिषङ्गः इत्युक्ते पराभवः इति अर्थः भवति। अत्र कीदृश अर्थः इत्युक्ते सः ह्यूमिलियेटेड् इति अर्थे भवति। कारणम् एकः दिलीपः सामान्यः नास्ति, प्रभावी अस्ति, बहु पराक्रमी अस्ति। सः धेनोः रक्षणं कुर्वन् अस्ति। एषा धेनुः अपि सामान्या नास्ति। अत्र एकः सिंहः तस्याः आक्रमणं करोति इत्युक्ते सः तस्य किञ्चित् लज्जा जाता अथवा ह्यूमिलियेटेड्, पराभवः। लज्जा इति न, पराभवः। जाताभिषङ्गः कः? दिलीपः। नृपतिः, अत्र दिलीपः वदामि, किन्तु नृपतिः इति पदमस्ति। नृपतिः जाताभिषङ्गः। सः कीदृशः नृपतिः? एकः सामान्यः वा? दिलीपः प्रसभोद्धृतारिः, प्रसवेन अरे शत्रवः तेन उद्धृताः। उद्धृताः इत्युक्ते मारिताः। उद्धरणम् इत्युक्ते मूलमस्ति चेत् तद् उपरि नयति, उद्धृत। अत्र उद्धृत इत्युक्ते तेषां नाशः कृतः, तेषां शत्रूणां। तदपि कथं? तत् प्रसवेन, बलेन, बलात्कारेण, बलेन युद्धं कृत्वा तादृशः नृपः। एवं नृपस्य दिलीपस्य विशेषणं प्रसभोद्धृतारिः, अनन्तरं नृपतिः, अनन्तरं सः कीदृशः? पुनः मृगेन्द्रगामी। तस्य गैट् सिंह इव, राजन सिंहनडै, मृगेन्द्रगामी। मृगेन्द्रः इत्युक्ते सिंहः, सिंह इव सः गच्छति इति। निनि इति एकः प्रत्ययः अस्ति। तद् सिंह इव गच्छति इति, मृगेन्द्र इव गच्छति इति मृगेन्द्रगामिन्। निनि प्रत्यय इन् इति भवति। अतः गामी इत्युक्ते गच्छति इति अर्थे भवति। अतः एषः तस्य गैट् कथं यः चलति इत्युक्ते मृगाणां राजा,
इन्द्र इत्युक्ते राजा, सिंहः, मृगाणां राजा मृगेन्द्रः, अत्र सिंहः। सिंहः यदा गच्छति तदा सः गच्छति इति कारणे सिंहस्य सिंह एव गच्छति इति सिंहगामी, अत्र सिंहस्थाने मृगेन्द्र इति लिखितमस्ति। अतः तादृशः दिलीपः नृपतिः सः कीदृशः इत्युक्ते सः मृगेन्द्रगामी, अनन्तरं सः प्रसवोद्धृतारिः, तादृशः पुनः एक विशेषणमेव, जाताभिषङ्गः अपि एक विशेषणं, किन्तु तद् मृगेन्द्रगामी अथवा प्रसवोद्धृतारी वा विशेषणं नास्ति। सः सर्वदा ईदृशं ह्युमिलियेटेड् भवति वा न, सः पराक्रमी। अस्मिन् सन्दर्भे सः जाताभिषङ्गः जातः, तद् तस्य सर्वदा तस्य विशेषणं नास्ति। मृगेन्द्रगामी सर्वदा तस्य विशेषणं, प्रसवोद्धृतादिः तस्य विशेषणं भवति, किन्तु सः सर्वदा सः पराक्रमी अस्ति। अस्मिन् सन्दर्भे यद्यपि तद् विशेषणं तद् तस्य सामान्यविशेषणम् इति न स्वीकुर्वन्तु, यद् अस्मिन् सन्दर्भे जाताभिषङ्गः स्पष्टं। तादृशः नृपतिः दिलीपः किं कृतवान्? निशङ्गात्, निशङ्ग इति तूणीर, अत्र कुयर् इति आङ्ग्लभाषायां तूणीरात् एक शरम् उद्धर्तुम् इष्टवान्, स्वीकर्तुम् अथवा बहिः आनेतुं। केन कारणेन? इदानीम् एकः सिंहः अस्ति, सिंहः आक्रमणं करोति, तस्य वधं करणीयं। वधं न करोति चेत् धेनुः नष्टा भवति, मारयति, सिंहः धेनुं मारयति एव। धेनोः रक्षणार्थम् अत्र सिंहस्य हननम् आवश्यकम्। अतः सः वदति वधाय, मारणार्थं, हन्तुं कीदृशस्य वध्यस्य, हन्तुं योग्यस्य। एकः सिंहः तत्र वने गच्छति इति कारणात् सः हन्तुम् इच्छति वा न? वनप्रदेशे सिंहः भवति एव, सः अपि वासं करोतु, अहमपि वासं करोमि, तादृशमेव भवति। किन्तु इदानीं सिंहः किं कृतवान्? सिंहः नन्दिन्याः उपरि आक्रमणं कृतवान् इति कारणात् सः हन्तुं योग्यः, वध्यस्य वधाय मारयितुं सः पुनः शरण्यः, तदपि नृपति दिलीपस्य एकं विशेषणं शरण्यः। अन्य एकं विशेषणमपि अस्ति। शरण्यः इत्युक्ते शरणे साधुः, एकः शरणम् इति गच्छति, तेषां रक्षणं करोति। शरणम् इत्युक्ते रक्षणं। तादृशः इदानीं धेनुः तस्य शरणे अस्ति, तस्य रक्षकः, धेनोः रक्षकः सः दिलीपः। अतः अत्र एक यत् प्रत्ययः, शरणे साधुः, रक्षणे साधुः इति अर्थे। तादृशः इदानीं तस्य दिलीपस्य स्थितिं पश्यतु। तादृश दिलीपः इदानीं किं कर्तुं शक्नोति? सः प्रथमं तस्य चिन्तने किं भवति? सिंहस्य मारणम् आवश्यकम्। अतः मारयितुं कः उपायः? तस्य तूणीरः अस्ति, तूणीरे बाणाः सन्ति, शरम् अस्ति, एकम् आनीय अनन्तरम् अत्र एतत् क्षिपति चेत् सिंहस्य मरणं भवति। अतः सः उद्धर्तुम् इष्टवान्, ऐच्छत्। अत्र सीन् तत्र समाप्तः। अनन्तरं किं जातम् अग्रिमश्लोके मिलति। इदानीं सीन् किं? अत्र नन्दिनी अस्ति, नन्दिन्याः उपरि एकः सिंहः आक्रमणं कृतवान्। नन्दिनी उच्चैः क्रन्दनं करोति। अत्र दिलीपः पश्यति। दिलीपः कीदृशः?
सः सामान्यः न, सः प्रसवोद्धृतारिः, प्रसवेन बलात्कारेण तस्य शत्रून् नाशयितुं, मारयितुं, हन्तुं समर्थः तादृशः। अनन्तरं सः नृपतिः, अनन्तरं सः शरण्यः। यः कोऽपि शरणं गच्छति चेत् तस्य समीपे सः तेषां रक्षणं करोति, तादृशः शरण्यः। अनन्तरं सः इदानीं कीदृशः जातः, जाताभिषङ्गः जातः, तस्य अपमानः जातः इति सः चिन्तितवान्। कारणं या धेनुः तस्य रक्षणे अस्ति तस्याः उपरि एकः सिंहः आक्रमणं करोति। इदानीं तेन किं करणीयं? धेनोः रक्षणं करणीयं। तद् कथं साध्यं भवति? सिंहस्य उपरि बाणं निक्षिप्य तद् सिंहं मारयित्वा धेनोः रक्षणं करणीयम्। अतः सः किं कर्तुम् इच्छति? तस्य पृष्ठभागे तूणीरः अस्ति, तूणीरे बाणाः सन्ति, एकबाणं स्वीकृत्वा तस्य उपरि क्षेपितुं सः इष्टवान्। एतदेव अत्र कवि वर्णयति। तदनन्तरं मृगेन्द्रस्य सिंहस्य उपरि, वध्यस्य सिंहस्य उपरि एषः बाणं चालयितुम् इष्टवान् इति अर्थे भवति। मृगेन्द्रगामी इत्युक्ते अत्र दिलीपः। वदाय वध्यस्य शरं शरण्यः जाताभिषङ्गः नृपतिः निषङ्गात् उद्धर्तुम् ऐच्छत् प्रसवोद्धृतारिः। एकैकपदस्य अहम् अर्थम् उक्तवान्। इतः परम् अस्माभिः एतद् अन्वयरचनाद्वारा अन्वयः करणीयः। अत्र पदानि इतस्ततः भवन्ति एव अत्र। तद् वयम् इदानीं किं कुर्मः? अत्र अन्वयः पुस्तके दत्तमस्ति, तद् एकवारं पठामः। सन्धिविषये अहम् उक्तवान् एव, इदानीं पदार्थविषये अपि अहम् उक्तवान्। इदानीम् अन्वयः ततः मृगेन्द्रगामी शरण्यः प्रसवोद्धृतारिः नृपतिः जाताभिषङ्गः सन्ने, जाताभिषङ्गः भूत्वा, सन् एक शत्रुपदम्, अस् धातोः सन्, पट् धातोः पठत् पठन् भवति, तादृशमेव अस् धातोः सत् सन् भवति। तादृशः स्थितौ सः वध्यस्य हन्तुं योग्यस्य मृगेन्द्रस्य वधाय, कस्य वधाय? मृगेन्द्रस्य, सिंहस्य वधाय निषङ्गात् शरम् उद्धर्तुम् ऐच्छत्, बाणम् उद्धर्तुम् ऐच्छत्। अनन्तरम् अत्र तात्पर्यं पुस्तके दत्तमस्ति, अहम् एकवारं पठामि, भवन्तः शृण्वन्तु। ततः अनन्तरं यदा दिलीपः सिंहम् अपश्यत्, धेनोः आक्रमणं च अशृणोत्, तदा तस्य अपमानः अभवत्। सः शत्रूणां विनाशने पटुः, आश्रितानां रक्षणे अपि समर्थः। सिंहेन नन्दिनी आक्रान्ता। तत्क्षणे एव दिलीपः सिंहं मारयितुं तूणीरात् बाणं स्वीकर्तुम् इष्टवान्। इदानीं वयम् अन्वयरचनां कुर्मः। क्रियापदं कुत्र अस्ति? क्रियापदम् ऐच्छत् इति क्रियापदम् अस्ति। ऐच्छत्। कः ऐच्छत्? नृपतिः ऐच्छत्, कर्तृपदम्। कीदृशः नृपतिः? जाताभिषङ्गः नृपतिः। पुनः कीदृशः? प्रसवोद्धृतारिः दिलीपः नृपतिः।
पुनः कीदृशः शरण्यः पुनः कीदृशः मृगेन्द्रगामी मृगेन्द्रगामी प्रसभोदृतारिः जाताभिषङ्गः नृपतिः ऐच्छत् इष्टवान् अनन्तरं किं कर्तुम् ऐच्छत् उद्धर्तुं स्वीकर्तुं तूणीरे बाणाः सन्ति एकं स्वीकर्तुं सः उद्धर्तुम् इष्टवान् कम् उद्धर्तुं शरम् उद्धर्तुं कस्मात् उद्धर्तुं निशङ्गात् उद्धर्तुं वीर् इति वदति किल यत्र बाणः भवन्ति कूड तदेव तद् पृष्ठभागे ते स्थापयन्ति यदा वयं रामस्य अथवा लक्ष्मणस्य चित्रं पश्यामः तत्र एतत् तूणीरं वयं द्रष्टुं शक्नुमः इदानीन्तनकाले कोऽपि तूणीरं स्वीकृत्य न गच्छन्ति इति कारणात् एतत् चित्रं दृष्ट्वा वयम् अवगच्छामः कस्मात् उद्धर्तुं निशङ्गात् किमर्थं वधाय हन्तुं कस्य वधाय मृगेन्द्रस्य सिंहस्य कीदृशस्य मृगेन्द्रस्य वध्यस्य हन्तुं योग्यस्य कारणं किं सः धेनोः आक्रमणं कृतवान् इति कारणात् वध्यस्य कदा ऐच्छति ततः तदनन्तरम् इदानीं सः तस्य आक्रमणं कृतवान् सिंहः तदनन्तरं सः आक्रमणं न करोति एकमार्गे गच्छति यथा उपविशति चेत् निश्चयेन दिलीपः तस्य सिंहस्य हननं कर्तुं मारयितुं न इच्छति एव अस्तु इदानीं पदविश्लेषणम् अत्र किमपि सन्देहः अस्ति वा पदविश्लेषणम् इत्युक्ते पदस्य एकैकपदस्य विषये विश्लेषणं विवरणम् इति अर्थे अत्र वद वद्यः इति अस्ति किल वद्यः वद प्लस् यत् वद्य इति भवति वदम् अर्हति इति अर्थे तद्धितः शरणम् इत्युक्ते रक्षणं तद् लक्षणं भवनं सर्वं ईदृशं शृणुमः चेत् ल्युट् इति प्रत्ययः कृदन्तः ल्युडन्तः शरणं यत् शरण्य तद् तद्धितः यत् तद्धितः पूर्वमपि वद यत् वद्य तादृशं शरण्य शरणे साधुः अतः रक्षकः शरण्यः इत्युक्ते शरणे साधुः इति अर्थः तद् अस्माकम् अर्थः रक्षकः इति अर्थे वयं स्वीकुर्मः अभिषङ्गः पराभवः अत्र अस्मिन् सन्दर्भे ह्यूमिलियेटेड् इति वयं स्वीकर्तुं शक्नुमः अथवा सः पराभवः अभवत् निशङ्गः तूणीरः उद्धर्तुम् उद्धर्तुम् इति उद् दृ तुमुन् अव्ययम् उद्धर्तुम् अस्तु इदानीं वयम् अत्र आगच्छामः ततः ततः एक अव्ययम् अनन्तरं मृगेन्द्रस्य मृगेन्द्रशब्दः अकारान्त पुल्लिङ्गः मृगेन्द्रशब्दः षष्ठी विभक्ति एकवचनम् अनन्तरं मृगेन्द्रगामी तस्य प्रातिपदिकं मृगेन्द्रगामिन् गुणिन् गुणी रोगिन् रोगी तादृशम् अतः अत्र नकारान्तः पुल्लिङ्गः मृगेन्द्रगामी शब्दः प्रथमा विभक्ति एकवचनम् अनन्तरं वदाय वद शब्दः अकारान्तः पुल्लिङ्गः वद शब्दः चतुर्थी विभक्ति एकवचनम् वद्यस्य वद्य अकारान्तः पुल्लिङ्गः वद्य शब्दः षष्ठी विभक्ति एकवचनम् शरम् शर अकारान्तः पुल्लिङ्गः शर शब्दः द्वितीय विभक्ति एकवचनम् शरण्यः शरण्य कारान्तः पुल्लिङ्गः शरण्य शब्दः प्रथमा विभक्ति एकवचनम् जाताभिषङ्गः
जाताभिषङ्गः अकारान्तः पुल्लिङ्गः जाताभिषङ्गशब्दः प्रथमा विभक्ति एकवचनं जाताभिषङ्गः अत्र नृपतेः विशेषणम् अतः पुल्लिङ्गपदम् नृपतिः इकारान्तः नृपतिशब्दः पुल्लिङ्गः प्रथमा विभक्ति एकवचनम् अनन्तरं निषङ्गात् निषङ्गशब्दः अकारान्तः पुल्लिङ्गः निषङ्गशब्दः पञ्चमी विभक्ति एकवचनम् अनन्तरम् उद्धर्तुं तुमुन् तुमुन् इत्युक्ते तद् अव्ययमेव भवति त्वा तुमुन् अव्ययम् उद् एक उपसर्गः दृ धातुः तुमुन् प्रत्ययः उद्धर्तुम् अनन्तरम् ऐच्छत् लङ् रूपम् इष् धातुः परस्मैपदी भूतकालः लङ् इत्युक्ते भूतकालः प्रथमपुरुष एकवचनम् अनन्तरं प्रसवोद्धृतारिः इकारान्तः पुल्लिङ्गः प्रसवोद्धृतारि शब्दः कविशब्दवत् पुल्लिङ्गः प्रथमा विभक्ति एकवचनम् अत्र किमपि सन्देहः अस्ति वा सन्देहः नास्ति चेत् वयं समासं पठामः समासः समस्तपदानि अत्र मृगेन्द्रस्य मृगाणाम् इन्द्रः मृगेन्द्रः षष्ठी तत्पुरुषः अनन्तरं पदं मृगेन्द्रस्य इति कारणात् षष्ठी विभक्ति सूचयितुं वयं तस्य इति सूचयामः मृगेन्द्रः तस्य मृगेन्द्रस्य मृगाणाम् इन्द्रः मृगेन्द्रः षष्ठी तत्पुरुषः अनन्तरं मृगेन्द्रगामी मृगाणाम् इन्द्रः मृगेन्द्रः षष्ठी तत्पुरुषः मृगेन्द्रः इव गच्छति इति मृगेन्द्रगामी उपपदसमासः अतः यदा विग्रहवाक्ये क्रियापदम् अस्ति चेत् तद् उपपदसमासः अतः मृगेन्द्रः इव सिंहः इव इति अर्थे मृगेन्द्र एव गच्छति इति मृगेन्द्रगामी यदा उपपदसमासः भवति तद् अत्र पदं किं भवति इति कृदन्तः भवति गम् प्लस् निनि निनि इति एकः कृत् प्रत्ययः अतः अस्य अस्मिन् अस्ति इति अतः सूचयितुं निनि इन् एव भवति गम् इन् गमिन् अत्र पुनः निनि इति कारणात् आदिवृद्धिः इति कारणात् गामिन् तद् गामिन् पुल्लिङ्गे किं भवति नकारस्य लोपः भवति पूर्वविद्यमानस्वरः दीर्घः भवति अतः एव गामी भवति गामिन् पुल्लिङ्गप्रातिपदिकं गामी भवति राजन् पुल्लिङ्गप्रातिपदिकं राजा भवति नकारस्य लोपः भवति पूर्वविद्यमानस्वरस्य दीर्घः भवति आत्मन् पुल्लिङ्गप्रातिपदिकम् अतः आत्मा नकारस्य लोपः भवति पूर्वविद्यमानस्य स्वरस्य दीर्घः भवति तादृशमेव अत्र गामिन् गामी अनन्तरं जाताभिषङ्गः जातः अभिषङ्गः यस्य सः एतत् सर्वं दिलीपस्य नृपतेः विशेषणम् इति कारणात् पुल्लिङ्गरूपम् बहुव्रीहि अन्यत्र अर्थः अत्र अभिषङ्गमध्ये न तिष्ठति जातकमध्ये न तिष्ठति दिलीपं प्रति गच्छति इति कारणात् बहुव्रीहि एव यत्र यत्र विशेषणं भवति तद् बहुव्रीहि एव भवति एकैक बहुव्रीहि पदमपि एकविशेषणं भवति तादृशमेव शत्रुपदमपि एकविशेषणं भवति शानच् पदमपि एकविशेषणं भवति बालकः पठन् गच्छति कीदृशः बालकः पठन् बालकः गच्छति अतः वन्दमानः बालकः बालकः कीदृशः बालकः वन्दमानः बालकः अतः शानच् भवतु शत्रु भवतु सर्वं विशेषणं भवति तादृशमेव अत्र बहुव्रीहिसमासः अपि विशेषणं भवति अतः विशेष्यमनुसृत्य तस्य लिङ्गः भवति अस्तु नृपतिः नृणां पतिः
नृपतिः नराणां प्रतिः नरपतिः भवति। नृणां पतिः नृपतिः, नृपः अपि भवति। नृणान् पाति इति नृपः, सर्वं नृपतिः नृपः नरपतिः नरपतिः अपि भवति। नराणां पतिः नरपतिः सर्वं राजा इति अर्थे भवति। नृणां पतिः नृपतिः षष्ठी तत्पुरुषः। प्रसवोद्धृतारिः प्रसवेन उद्धृताः, बलात्कारेण बलेन उद्धृताः प्रसवोद्धृताः। तृतीय तत्पुरुषः प्रसवोद्धृताः अरयः येन सह प्रसवोद्धृतारिः। अरयः इत्युक्ते अरिः शत्रु इति अर्थे, शत्रवः। प्रसवोद्धृताः शत्रवः येन सह प्रसवोद्धृतारिः। अत्र प्रसवोद्धृतारिः दिलीपः, तदपि बहुव्रीः। कारणम् अत्र अर्थः अन्यत्र गच्छति। कम् अन्वेति, नृपतिम् अन्वेति इति कारणात् एतद् बहुव्रीः। नृपतेः सर्वं विशेषणम्। अस्तु, अनन्तरम् अत्र श्लोकं पश्यामः चेत् अत्र अर्थालङ्कारः इति किमपि नास्ति, किन्तु अनुप्रासः अस्ति। मृगेन्द्रस्य मृगेन्द्रगामी वदाय वद्यस्य शरणं शरण्यः जाताभिषङ्ग निषङ्गात् उद्धर्तुम् अनन्तरं प्रसवोद्धृतारि एकानुप्रासः अस्ति, अनुप्रासः अस्ति, तदेव। अनन्तरम् अत्र वृत्तम् उपजाति। कारणं किम्? अत्र तथा, अत्र ता ह्रस्व इति कारणात् एतत् लघुसंज्ञां प्राप्नोति, अतः उपेन्द्रवज्रा। अनन्तरं ततो मृगेन्द्रस्य मृगेन्द्रगामी वदाय, पुनः अत्र लघु ह्रस्व इति कारणात् लघु, अतः उपेन्द्रवज्रा उपेन्द्रवज्रा उपेन्द्रवज्रा। पुनः जाताभिषङ्गः जा गुरु संज्ञां प्राप्नोति दीर्घ इति कारणात्। अनन्तरम् उद्धर्तुं उकारः ह्रस्व, किन्तु परे एक संयुक्ताक्षरम् अस्ति इति कारणात् गुरुसंज्ञां प्राप्नोति, अतः तृतीय अनन्तरं चतुर्थपाद इन्द्रवज्रा। अतः उपेन्द्रवज्रा उपेन्द्रवज्रा इन्द्रवज्रा इन्द्रवज्रा मिश्रणम् इति कारणात् उपजातिवृत्तम्। अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् पृच्छतु। मृगेन्द्रगामी मृगेन्द्रः इव गच्छति उपपद समासं सोन्नेन्। आम्, मृगेन्द्र गमनम् इव गमनं यस्य सः बहुव्रीह्यावं वक्तुं शक्यते वा महोदय? मृगेन्द्र इव गमनं यस्य सः इति वक्तुं शक्यते, किन्तु समस्तपदं किं भवति? मृगेन्द्रगमनः इति पदं भवति, किन्तु कविः मृगेन्द्रगामी इति पदप्रयोगं कृतवान्। अतः तद् अनुसृत्य अस्माभिः विग्रहवाक्यं रचनीयम्। अतः एव मृगेन्द्र इव गच्छति इति उपपदसमासः भवति चेतेव मृगेन्द्रगामी इति पदप्राप्तिः। अन्यथा बहुव्रीः कुर्मः चेत् मृगेन्द्रगमनम् इव गमनं यस्य सः इति वदामः चेत् तत् मृगेन्द्रगमनः इति पदं मिलति, तद् अपेक्षितपदं नास्ति इति कारणात् वयं तादृशं विग्रहवाक्यं न लिखामः। वयं शान्तिमन्त्रम् उक्त्वा समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति।